उत्तमचरितम् पंचमोध्याय देवी दूत संवाद ऋषिरुवाच पुरा शुंभ निशुंभाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृदा मदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौबेरमधयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्त्रदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्द्यपराजिताम् तयास्माकं वरो दत्तो यथापल्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापद इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचु नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानामखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः। चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्यपि हन्तु चावद। या साम्प्रतं चोद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती। स्तोतुमभ्याययौ तो ये जाह्नव्यां नृपनन्दन। साब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिः स्तूयतेऽत्रका। शरीरकोशतश्चास्याः समुद्भूताब्रवीत् शिवा। स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समस्तैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका। कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णा भूल्सापि पार्वती। कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिका परं रूपं बिभ्रति सुमनोहरं। हन्तास्मितौ महावीर्या वित्युक्त्वा त्रिदशांस्तदा। प्रतस्थे हिमवच्छृङ्गं सिद्धचारणसेवितं। गन्धर्वयक्षचरिदमप्सरोगणसेवितं। ततो देवा महाभागा जग्मुस्ते हृष्टमानसाः। तस्मिन् गिरिवरे रम्ये डोलामारुह्य काञ्जनीं। गायन्तीव हसन्तीव बिभ्राणारूपमुत्तमम्। उवास साचिरं कालं देवानां हितकाम्यया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं। ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः। यदृच्छया पर्यडन्तौ मेदिनीं कामरूपिणौ। तौ दृष्ट्वा तत्र चार्वङ्गीं विस्मयाविष्टचेतसौ। जग्मतु स्वपुरं राजन् शुम्भदर्शनलालसौ। ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा। काप्यास्ते स्त्रीमहाराज भासयन्ति हिमाचलम्। नैव तादृक्क्वचिद्रूपं दृष्टं केनचिदुत्तमम्। ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरा। स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती
दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। नैव देवी न गंधर्वी नासुरी न च पन्नगी दृष्ट्वपूर्वा क्वचिन्नारी श्रुतपूर्वापि न प्रभो त्रैलोक्येयाः सुचार्व्यंग्यो भावहावसमन्विताः। आदाय तिलशस्तासां निर्मिता स्त्री तिलोत्तमा तिलोत्तमसहस्राणां तिलांशेनैव निर्मिता। भ्राजते पर्वतस्याग्रे डोलामारुह्य काञ्जनीम् ऊनषोडशवर्षेव सम्पूर्णनवयौवनौ चतुर्दशानां लोकानां देवतेव विराजते। नैव तस्या पिता तत्र न भ्राता नापि बान्धवाः न चान्ये रक्षितारश्च सैका तिष्ठति निर्जने। तां रूपसंवदोपेतां यौवनोत्तमशालिनीं तवैव योग्यां दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे। ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः। विमानं हंसयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेष महापद्म समानीतो धनेश्वरात्। किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्गजां छत्रं ते वारुणं गेहे काञ्जनश्राविष्ठति। तधायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्दिदा नाम शक्तिरीश त्वया हृता पाश सलिलराजस्य भ्रातुस्तव परिग्रहे। निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निश्चापि ददौ तुभ्यमग्निशौचे च वाससि। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचशुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति संवृत्या तथा कार्यं त्वया लघु। निशम्य दैत्यराजस्य सुग्रीवो नयगोविदः तथेति चोक्त्वा प्रययौ स्वल्पसैन्यसमन्वितः। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां तत प्राह श्लश्नं मधुरया गिरा। दूत उवाच देवी दैत्येश्वर शुम्भस्त्रैलोक्य परमेश्वर दूतोऽहं प्रेषितस्तेन त्वल्सकाशमिहागतः। अव्याहदाज्ञ सर्वासु यः सदा देवयोनिषु निर्जिदाखिलदैत्यारिः स यदाह शृणुष्व तत्। मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक्। त्रैलोक्यवररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च कृतं देवेन्द्रवाहनं क्षीरोदमधनोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवससंज्ञं तत्प्रणिपत्य समर्पितम्। यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो
रत्नभुजो वयम् माम् वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गि रत्नभूतासि वैयतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गंभीरांदस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित्त्वयोदितं त्रैलोक्याधिपति शुंभो निशुंभश्चापि तादृशः किन्द्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदागच्छतु शुंभोत्र निशुंभो वा महासुर मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु धूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमां स्तिष्ठेदग्रे शुंभनिशुंभयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशागर्षणनिर्धूतगौरवा मागमिष्यसि देव्युवाच एवमेतत् बली शुंभो निशुंभश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वं गच्छ मयैवोक्तं यदेतत् सर्वमादृत यदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देवीदूतसंवादो नाम पञ्चमोऽध्यायः।